इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको युवराज भट्टराई। आदौ मुख्य वार्ताः। भारतीय जनता पार्टी दलस्य वरिष्ठः सांसदः ओम बिड़ला एनडीए इति राष्ट्रीय जनतांत्रिक संयुतिः लोकसभा अध्यक्ष पदाय प्रत्याशी भविष्यति। विपक्षी संयुत्या अपि के सुरेशः प्रत्याशी कृतो वर्तते। अष्टादश्याः लोकसभायाः द्वितीय दिवसस्य शुभारम्भः सदने निर्वाचितानां नूतनानां सांसदानां निरन्तरं शपथग्रहणेन साकं सञ्जातः। दिल्ल्याः मुख्यमंत्री अरविंद केजरीवालः कारागृहे एव स्थास्यति, यतो हि दिल्ली उच्च न्यायालयेन धनशोधन प्रकरणे तस्य मुक्ति याचिका निरस्तीकृता। विकिलीक्स इत्यस्य संस्थापकः जूलियन असांजे इत्येषः अमेरिका देशीयैः अधिकारिभिः सह पारस्परिक सहभागित्वस्य अनन्तरं ब्रिटेन देशस्य कारावासतः विमोचितः। अपि च आईसीसी इति अन्ताराष्ट्रिय क्रिकेट परिषदः 20-प्रति-20 विश्वचषकीय स्पर्धायोजनस्य उपान्त्यचक्रीयाः प्रतिस्पर्धाः निश्चप्रचं सञ्जाताः सन्ति। अथ वार्ताः विस्तरेण। भारतीय जनता पार्टी दलस्य वरिष्ठ सांसदः ओम बिड़ला एनडीए इति राष्ट्रीय जनतांत्रिक संयुतिः लोकसभाध्यक्ष पदाय प्रत्याशी भविष्यति। अपरत्र च विपक्षी संयुत्या अपि लोकसभाध्यक्ष पदार्थं कांग्रेस दलस्य सांसदः के सुरेशः प्रत्याशी कृतो वर्तते। ध्येयमस्ति यत् ओम बिड़ला विगते सत्रेपि लोकसभाध्यक्षः आसीत्। अद्य उभाभ्यामपि प्रत्याशिभ्याम् अध्यक्ष पदार्थं निज निज नामांकनं भरितम्। अध्यक्षस्य प्रचयनं श्वः भविष्यति। अतः प्राक् प्रशासनं विपक्षश्च अस्मै पदाय सर्वसहमतिं यावत् प्राप्तुं नैव पारितवन्तौ। संसदः बहिस्तात् सञ्चारमाध्यमैः साकं संवदता केन्द्रीयमन्त्रिणा पीयूषगोयलेन प्रोक्तं यत् अस्मिन् विषये केन्द्रीयमन्त्रिणः राजनाथसिंहः अमितशाहः जगत्प्रकाशनड्डश्च कांग्रेसदलस्य नेत्रा केसी गोपालेन डीएमके दलस्य नेता टीआर बालू इत्यमुना च साकं उपवेशनं समाचरितवन्तः। विपक्षस्य नेतारः ओम बिड़ला वर्याय समर्थन प्रदानात् पूर्वं उपाध्यक्षस्य नामनो घोषणार्थं बलं प्रयच्छन्तः आसन्। श्री गोयलेन भणितं यत् ते विपक्षिणः संसूचिताः सन्ति यत् उपाध्यक्ष पद घोषणा प्रकरणं अध्यक्ष निर्वाचन समये एव समाधास्यते। अमुना प्रतिपादितं यत् विपक्षिभिः ये समयाः उपस्थापिताः सन्ति ते समेपि समयाः सर्वकारेण पूर्वमेव निराकृताः सन्ति। अस्माकं वार्ताहरो वर्णयति यत् लोकसभायाः अध्यक्षस्य निर्वाचनं स्वाधीनता कालादेव विनैव प्रतिस्पर्धया सम्पद्यते, किन्तु ऐदं प्राथम्येन अस्मै पदाय अपि निर्वाचनं विधीयते। अष्टादश्याः लोकसभायाः द्वितीय दिवसस्य शुभारम्भः सदने निर्वाचितानां नूतनानां सांसदानां शपथग्रहणेन साकं सञ्जातः। कांग्रेस दलस्य गोवाल कागड़ा पदवी इत्यमुना हिंदी भाषया शपथग्रहणं कृतं। तत्रैव सांसदः बच्चव छोभा मराठी भाषया शपथम् अभिस्वीकरोत्। भारतीय जनता पार्टी दलस्य सांसदया स्मिता उदया वाघ वर्यया मराठी भाषया शपथवचनं गृहीतम्। अपरत्र च अनूप संजय धोत्रे कांग्रेसस्य बलवंत दौलत बारवे शिवसेना दलस्य डॉक्टर श्रीकांत एकनाथ सिंधे शिवसेनायाः नरेश गणपत महस्के सहिताः अन्येपि नैके सांसदाः शपथग्रहणं स्वीकृतवन्तः। ध्येयमस्ति यत् विगत दिनात् नवनिर्वाचितानां सांसदानां शपथग्रहण समारोह प्रवर्तमानः अस्ति। अत्रांतरे गतदिने 66-200 सांसदैः अन्यैश्च अद्य शपथवचनं स्वीकृतम्। अवशिष्टाः सांसदाः स्वस्तने शपथवचनं स्वीकरिष्यन्ति। दिल्ल्याः मुख्यमंत्री अरविंद केजरीवालः अग्रेपि कारागृहे एव स्थास्यति, यतो हि दिल्ली उच्च न्यायालयेन धनशोधन प्रकरणे तस्य मुक्ति याचिका निरस्तीकृता। न्यायमूर्तिनः सुधीर कुमार जैनस्य एकेन अवकाशपीठेन प्रवर्तन निदेशालयस्य तस्यां याचिकायां निजादेशः प्रख्यापितः यस्यां केजरीवालाय मुक्तिप्रदानस्य निम्नन्यायालयस्य आदेशं रोद्धुम् अभ्यर्थनं कृतमासीत्।
अवधेयं वर्तते यत् अरविंद केजरीवालः दिल्ल्याः मद्यनीति सम्बद्ध प्रवञ्चनायां मार्चमासस्य एकविंशे दिनांके निगडितः आसीत्। मई मासे लोकसभा निर्वाचन प्रचारार्थं सर्वोच्च न्यायालयेन तस्य अल्पावधिक मुक्ति याचिका स्वीकृता आसीत्। तदनु असौ जून मासस्य द्वितीय दिवसे कारागृहं प्रति प्रत्यावर्तितवान्। संस्कृत वार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूजोन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना 75th-century वर्षे आपत्काल प्रवर्तनस्य विरोधकर्तृभ्य सर्वेभ्य सर्वसाधारणजनेभ्य श्रद्धाञ्जलिः समर्पितः। एकस्मिन् सामाजिक संचार संजालीये सन्देशे श्रीमोदिना व्यलेखि यत् एतद्दिनं स्मारयति यत् कथंकारं कांग्रेस दलेन जनानाम् आधारिक स्वतंत्रता नष्टं नीता आसीत्। देशस्य संविधानञ्च पादतले विमर्दितमासीत्। अमुना प्रोदितं यत् तात्कालिक कांग्रेस शासनेन समेपि लोकतान्त्रिकाः सिद्धान्ताः अवहेलिताः, देशश्च कारागृहत्वेन परिवर्तितः। अमुना भणितं यत् इमे तयेव जनाः सन्ति यहि नैकेषु अवसरेषु 56-300 अनुच्छेदः प्रवर्तितः आसीत्। संचार माध्यमानां स्वाधीनतायाः अपहरणार्थं विधेयकानि प्रस्तावितानि आसन्। संघवादश्च विनाशितः, संविधानस्य सर्वेपि नियमः एतैरेव उल्लंघिताः इत्यपि प्रधानमन्त्री प्रत्यवोचत्। विकिलीक्स इत्यस्य संस्थापकः जूलियन असांजे इत्येषः अमेरिका देशीयैः अधिकारिभिः पारस्परिक सहभागित्वस्य अनन्तरं ब्रिटेन देशस्य कारावासतः विमोचितः। असांजे इत्येषः राष्ट्रिय रक्षा सूचनायाः प्राप्तेः, तस्याः सूचनायाश्च उद्घाटनस्य, षड्यन्त्रस्य, आपराधिक आरोपेषु दण्डितो जातः आसीत्। पञ्चवर्षाणां कारावासानन्तरम् अस्मै लन्दनस्य उच्चन्यायालयेन मुक्तिः प्रदत्ता अस्ति। वित्तमन्त्री श्रीमती निर्मला सीतारामन् अद्य नवदिल्ल्यां व्यापार सेवा क्षेत्रस्य प्रतिनिधिभिः साकं सप्तम वित्त संकल्पना पत्रकस्य प्रस्तावनात् पूर्वं परामर्शोपवेशनम् आचरितवती। एतत् परामर्श मन्त्रणोपवेशनं मन्त्रीवर्यया एव अध्यक्षितमासीत्। उपवेशने केन्द्रीय वित्त राज्य मंत्री पंकज चौधरी, मुख्य आर्थिक परामर्शदाता वी अनंत नागेश्वरन, वित्त सचिव टीवी सोमनाथन, व्यय विभागीय सचिव, आर्थिक कार्य विभागस्य च सचिव, वाणिज्योद्योग मंत्रालयस्य च सहभागं कृतवन्तः। ध्येयमस्ति यत् सीतारामन वर्यया अतः पूर्वं व्यापारिकाणां श्रमिकाणां च संघानां प्रतिनिधिभिः साकमपि परिचर्चोपवेशनम् आचरितम् आसीत्। केन्द्रीय उपभोक्तृ कार्य खाद्य वितरण मन्त्री प्रह्लाद जोशी इक्षुदण्डस्य स्थायितापूर्वकं विविधोत्पादन कृते वैश्विक सहयोगं समाहूतवान्। दिल्ल्याम् अन्ताराष्ट्रिय इक्षु संघटन परिषदः 64वें उपवेशनावधौ एकस्यां कार्यशालायां श्रीजोशी समुदीरितवान् यत् कस्याश्चिदपि योजनायाः कार्यान्वयने निष्पादने च उपभोक्तॄणां कृषकाणाम् उद्योगानां च कल्याणेषु सामञ्जस्य स्थापनम् अत्यावश्यकं वर्तते। वार्ताहरैः सम्भाषमाणः श्रीजोशी कथितवान् यत् भारतम् अन्ताराष्ट्रिय इक्षुसङ्घटनस्य उपवेशनस्य आतिथ्यं 12 वर्षाणां दीर्घकालाद् अनन्तरं निर्वहति। एतस्मिन् उपवेशने कृषकाणाम् उपभोक्तृकल्याणे संरक्षणे च प्रारम्भिकस्तरे विचार विमर्शः भविष्यति। आईसीसी इति अन्ताराष्ट्रिय क्रिकेट परिषदः 20-20 विश्वचषकीय स्पर्धायोजनस्य उपान्त्यचक्रीया प्रतिस्पर्धाः निःसप्रचं सञ्जाताः सन्ति। प्रथमे द्वन्द्वे भारतस्य स्पर्धा विगत विजेतृदलेन इंग्लैण्ड देशेन साकं बृहस्पतिवासरे ज्ञानक्रीडाङ्गणे भविष्यति इति वार्ताः।